कुमुदकुन्दरः कुन्दः पर्जन्यः पावनो निलः कुमुद कुन्दर कुन्दः पर्जन्यः पावनो निलः अमृतांशो मृतवपुस् सर्वज्ञस् सर्वतोमुखः श्लोक कुमुद कुन्दर कुन्दः पर्जन्यः पावनो निलः अमृतांशो मृतवपुस् सर्वज्ञः सर्वतोमुखः सुलभस् सुव्रतस् सिद्धश् शत्रुजित् चत्रुतापनः सुलभस् सुव्रतस् सिद्धश् शत्रुजित् चत्रुतापनः न्यग्रो धोधुम्बरो न्यग्रो धोधुम्बरो सुलभस् सुव्रतस् सिद्धश् शत्रुजित् चनुरांद्र निषुद्धनः न्यग्रो धोधुम्बरो श्वास्तश्चाणूरांद्र निषूदनः सुलभस् सुव्रतस् सिद्धश् शत्रुजित् शत्रुतापनः न्यग्रो धोधुम्बरो श्वस्तश्चाणूरांद्र निषूदनः। श्लोक 89 सहस्रार्चिस् सप्तजिह्वस् सहस्रार्चिस् सप्तजिह्वस् सप्तैदास् सप्तवाहनः सहस्रार्चिस् सप्तजिह्वस् सप्तैदास् सप्तवाहनः सहस्रार्चिस् सप्तजिह्वस् सप्तैदास् सप्तवाहनः अमूर्ति रणघो चिन्त्यो अमूर्ति रणघो चिन्त्यो भयकृद् भयनाशनः you can understand, no? Vinash of bhayam, there won't be any fear at all. If you chant Vishnu Sahasranama, all the bhayam will get vanished. It will get dvamsam added. Sahasrarchis sapta jihvas saptaidas saptavahanaha amurti ranago chintyo bhayakrud bhayanashanaha nashanaha सहस्रार्चिस् सप्तजिह्वस् सप्तैधास् सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद् भयनाशनः. We'll do 90 today. Anur Brihat Krishas Krishas Anur Brihat Krishas Stulo Anur Brihat Krishas Stulo गुणभृन् निर्गुणो महान अनुर्बृहत् कृशस्तूलो गुणभृन् निर्गुणो महान अधृतस् सास्यः प्राग्वंशो वंशवर्धनः वंशवर्धनः अधृतस्वधृतस्वास्यः अनुर्बृहत् कृशस्तूलो गुणभिन्निर्गुणो महान् अधृतस्वाधृतस्वास्यः प्राग्वंशो वंशवर्धनः.